इदानीं वयम् अधोलिखितानां गमादीनां धातूनां प्रथमपुरुषस्य एकवचने प्रयोगविषये आलोचनां करिष्यामः। तत्र आदौ गम् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति गच्छति। अस्य वाक्ये प्रयोगः भवति एषः बालकः विद्यालयं गच्छति। अनन्तरं खाद् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति खादति। अस्य वाक्ये प्रयोगः भवति एषः बालकः मधुरं फलं खादति। अनन्तरं पा धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति पिबति। तस्य वाक्ये प्रयोगः भवति एषः बालकः चषकेण जलं पिबति। अनन्तरं पठ् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति पठति। तस्य वाक्ये प्रयोगः भवति एषः बालकः मनोयोगेन पुस्तकं पठति। अनन्तरं लिख् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति लिखति। तस्य वाक्ये प्रयोगः भवति एषः बालकः लेखनपत्रे लिखति। अनन्तरं क्रीड् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति क्रीडति। तस्य वाक्ये प्रयोगः भवति एषः बालकः क्षेत्रे कन्दुकेन क्रीडति। अनन्तरं धाव् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति धावति। तस्य वाक्ये प्रयोगः भवति एषः बालकः मार्गे वेगेन धावति। अनन्तरं मृत् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति नृत्यति। तस्य वाक्ये प्रयोगः भवति एषः बालकः अङ्गने नृत्यति। अनन्तरं हस् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति हसति। तस्य वाक्ये प्रयोगः भवति एषः बालकः अतीव प्रसन्नः भूत्वा हसति। अनन्तरं पत् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति पतति। तस्य वाक्ये प्रयोगः भवति एषः बालकः क्षेत्रे अकस्मात् पतति। अनन्तरं गै धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति गायति। यस्य वाक्ये प्रयोगः भवति एषः बालकः गीतं गायति। इदानीम् अन्ते दृश् धातुः तस्य प्रथमपुरुषस्य एकवचने रूपं भवति पश्यति। तस्य वाक्ये प्रयोगः भवति एषः बालकः आकाशे चन्द्रं पश्यति। Please do like, comment and share this video to help Sanskrit lovers.